मूलसूत्रं प्रवक्ष्यामि चाणक्येन यथोदितं यस्य विज्ञानमात्रेण मूर्खो भवति पंडितः। प्रणम्य शिरसा विष्णुं त्रैलोक्याधिपतिं प्रभुं नानाशास्त्रोद्धृतं वक्ष्ये राजनीतिसमुच्चयम्। चाणक्यमिदमाणिक्यं कंठे गृह्णाति यो नरः सौज्यः सततं लोके देवे बृहस्पतिर्यथा। मातृभक्तः चाणक्यः। शिशुः चाणक्यस्य मात्रा सह सम्भाषणं वर्तते। मातः त्वं क्रन्दसि अमृत्र तव सौभाग्यं दृष्ट्वा क्रन्दामि। कीदृशं सौभाग्यं तव हस्तेन मगधस्य निर्माणं भविष्यति। किन्तु मातः अहं किं करिष्यामि। पुत्र त्वं मगधस्य प्रधानामात्यः भविष्यति। मातः त्वम् एतत् कथं ज्ञातवती। दर्पणं प्रदर्श्य वस्य पुत्र तव सम्मुखदन्ते सौभाग्यस्य चिह्नम् अस्ति। किन्तु मातः एषः तु आनन्दस्य विषयः वर्तते। त्वं किमर्थं क्रन्दसि। अरे समाजे एवं दृश्यते यदा जनाः ज्येष्ठाः श्रेष्ठाः च भवन्ति तदा निजलोकान् न पृच्छन्ति विस्मरन्ति एव। तथैव त्वं मां विस्मरिष्यसि। एषा हि मम दुश्चिन्ता इति कथयित्वा दुःखं प्रकटितवती। एवं वा तर्हि पश्य इति कथयन् बालः चाणक्यः प्रस्तरेण दन्तम् उत्पाटितवान्। क्षणेन एव मातुः दुःखं दूरीकृतवान्। तद्दृष्ट्वा माता आश्चर्यान्विता अभवत्। तस्याः नेत्राभ्यां लोतकबिन्दवः निर्गताः। पुत्र तव हस्तेन मातृभूमेः मङ्गलं भविष्यति। देशस्य इतिहासे तव नाम स्थास्यति। लोकाः त्वां सर्वदा स्मरिष्यन्ति। एतद् मम आशीर्वचनम्। कालान्तरे एषः चाणक्यः कौटिल्यरूपेण ख्यातः अभवत्। सः राजनीतिशास्त्राणि अर्थशास्त्राणि च संस्कृतेन नन्दवंशस्य विलोपं कृतवान्। चन्द्रगुप्तस्य हस्ते शासनभारम् अर्पितवान्। सः रामायणस्य वाक्यम् उद्घोषितवान्। अपि स्वर्णमयी लङ्का न मे रोचते लक्ष्मण जननी जन्मभूमिश्च स्वर्गादपि गरीयसी इति। तव हस्तेन मगधस्य निर्माणं भविष्यति। किन्तु माता अहं उचितेन पदेन शून्यस्थानं प्रयत। उचितपदेन शून्यस्थानं पूर्ण कर। तदनन्तरं मातृभाषया अनुवादः कृतः। मातृभाषया अनुवादः कर। तव हस्तेन मगधस्य निर्माणं भविष्यति। तम सम्मुखदन्ते सौभाग्यस्य चिह्नम् अस्ति। त्वं किमर्थं क्रन्दसि। तथैव त्वां मां विस्मरिष्यसि। तस्याः नेत्राभ्यां लोतकबिन्दवः निर्गताः। चाणक्यः कौटिल्यरूपेण ख्यातः अभवत्। तदनन्तरं षड्प्रश्नः वर्तते। शुद्धपदं रचयत। प्रधानामात्यः किम् अर्थं किमर्थं स्वर्गात् स्वर्गादपि आश्चर्यान्विता निहितगता निर्गताः दुःचिन्ता दुश्चिन्ता। वाक्यानि रचयत। भविष्यति करिष्यामि स्मरिष्यन्ति स्थास्यति विस्मरिष्यसि। तव कृते करणीयम् इति उच्चैः पठत लिखत च। सः बालकः पठिष्यति। त्वं पठिष्यसि अहं पठिष्यामि। सः हसिष्यति गमिष्यति भ्रमिष्यति। एवमेव। तदनन्तरं दृश् धातु
शून्यस्थानं प्रयतयति। बालकः द्रक्ष्यति, त्वं द्रक्ष्यसि, अहं द्रक्ष्यामि। बालकौ दृश्यतः, वयं युवां द्रक्ष्यथः, आवां द्रक्ष्यावः। बालकाः द्रक्ष्यन्ति, यूयं द्रक्ष्यन्ति, द्रक्ष्यन्ति, द्रक्ष्यावः, द्रक्ष्यामः। तदन फर्स्ट दृजात द्रक्ष्यति, द्रक्ष्यतः, द्रक्ष्यन्ति, द्रक्ष्यन्ति, द्रक्ष्यामि, द्रक्ष्यावः, द्रक्ष्यसि, द्रक्ष्यथः, द्रक्ष्यथ, द्रक्ष्यामि, द्रक्ष्यावः, द्रक्ष्यामः। पठति, पठतः, पठन्ति, पठसि, पठतः, पठथः, पठामि, पठावः, पठामः। एवमेव करिष्यति, करिष्यतः, करिष्यन्ति, करिष्यसि, करिष्यथः, करिष्यथ, करिष्यामि, करिष्यावः, करिष्यामः। स्थास्यति, स्थास्यतः, स्थास्यन्ति, स्थास्यसि, स्थास्यथः, स्थास्यथ, स्थास्यामि, स्थास्यावः, स्थास्यामः। एवमेव निधातुः निश्चयति, निश्चयतः, निश्चयन्ति, निश्चयसि, निश्चयतः, निश्चयथ, निश्चयामि, निश्चयावः, निश्चयामः। पश्यन्तु सर्वे, अत्र केवलं धातु प्रकरणस्य धातुविभागस्य यत् लकाराणि वर्तन्ते तेषु लृट् लकार भविष्यत्काले एतत् अत्र दीयते। तदनन्तरं वर्तते नीतिमञ्जरी। नीतिमञ्जरी नाम किं? तस्मिन् विषये एकः श्लोकः वर्तते। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। नीति, नैतिकता। श्रुतो हितोपदेशोऽयं पाटवं संस्कृतोक्तिषु वाचां सर्वत्र वैचित्र्यं नीतिविद्यां ददाति च। अत्र संस्कृतसाहित्य, संस्कृतज्ञानं, संस्कृतश्लोकाः नीतिविद्यापरकं श्लोकं वर्तते। यत् जीवने आचरणं करिष्यामः चेत् जीवनस्य उन्नतिः भविष्यति, उत्तरोत्तर उन्नतिः भविष्यति। अत्र दीयते नीतिमञ्जरी। संस्कृतसाहित्यं नीतिरत्नावलिभिः सुसमृद्धं वर्तते। नीतिमञ्जरी। संस्कृतसाहित्यं नीतिरत्नावलिभिः समृद्धं वर्तते। शृङ्खलित मानवसमाजसङ्घटनाय महात्मानः नीतिश्लोकान् विरचितवन्तः। छात्राणां चरित्रनिर्माणाय नीतिकाराणां कतिचित् श्लोकाः अत्र उपस्थापिताः। ते वर्तन्ते: अभिवादनशीलस्य नित्यं वृद्धोपसेविनः, चत्वारि तस्य वर्धन्ते आयुर्विद्यायशो बलम्। यः जनः पूज्यान् गुरुजनान् प्रणमति, सर्वदा वयोज्येष्ठान् सेवापरायणः भवति, तेषाम् आशीर्वादात् प्रणमतः जनस्य चत्वारि वर्धन्ते। सः दीर्घायुः, विद्वान्, यशस्वी, शक्तिमान् च भवति। अन्य एकश्लोकं भगवद्गीतायामपि अस्ति: देवद्विजगुरुप्राज्ञा पूजनम् इति शारीरिकं तपस्यां वर्तते। इति भगवता कृष्णेन उक्तम्। तदनन्तरं द्वितीयं श्लोकं वर्तते: सर्वदुर्जनयोर्मध्ये वरं सर्वो न दुर्जनः, सर्पो दशति कालेन दुर्जनस्तु पदे पदे। पश्यन्तु, सर्वः भयप्रदः, खलः अपि मारात्मकः, परन्तु सर्वखलयोर्मध्ये सर्वः दुर्जनात् श्रेयस्करः। यतः सर्वः मनुष्यं सकृत् दशति,
मंदबुद्धिः दुर्जनस्तु बारंबारम् अनिष्टं करोति। स्वः कार्यमद्य कुर्वीत पूर्वाह्णे चावराह्निकम् न हि प्रतीक्षते मृत्युः कृतमद्य न वा कृतम्। अर्थात बुद्धिमान नरः आगामी दिनस्य कार्यम् अद्य एव करोति, अपराह्नस्य कार्यं पूर्वाह्णे सम्पादयति। कार्यं समाप्तम् असमाप्तं वा भवतु, मृत्युः महाकालः कमपि न अपेक्ष्यते। तदनन्तरं गते शोकं न कुर्वीत, भविष्यं नैव चिन्तयेत्, वर्तमानेषु कालेषु वर्तयन्ति विचक्षणाः। बुद्धिमान व्यक्तेः लक्षणम् अत्र श्लोके दीयते। विगतः विषयः न चिन्तनीयः, भविष्यकाले किं भविष्यति तदपि न चिन्तयेत्। विज्ञाः जनाः वर्तमानघटनाविषये एव चिन्तयन्ति, तदनन्तरं कार्यं कुर्वन्ति च। पञ्चमश्लोकं वर्तते अल्पानामपि वस्तूनां संहतिः कार्यसाधिका, तृणैरारभ्यते रज्जुः तया नागोऽपि बध्येत्। नागः मीन्स एलिफेंट, हस्ति। अल्पानि अपि वस्तूनि यदि मिलितानि भवन्ति तर्हि तैः महत्कार्यं साधितं भवति। तृणानि यदि पृथक् सन्ति तानि दुर्बलानि भवन्ति, परन्तु यदि तानि एकत्र कृत्वा मनुष्यः रज्जुरूपेण व्यवहरति तया रज्ज्वा महाबलस्य गजस्य अपि बन्धनं कर्तुं शक्यते। षड्श्लोकः अत्र वर्तते गुणवज्जनसम्पर्कात् याते स्वल्पोऽपि गौरवं, पुष्पमालानुषङ्गेन तृणं शिरसि धार्यते। नीचः जनः गुणिजनस्य संसर्गात् गौरवान्वितः भवति, तुच्छम् अपि तृणं पुष्पमालया सह देवतायाः मस्तके स्थानं प्राप्नोति। पञ्चैव पूजयन् लोके यशः प्राप्नोति केवलं, देवान् पितॄन् मनुष्यान्श्च गुरून् तिथिवञ्चमान्। संसारे पञ्च एव पूज्याः भवन्ति, ते देवाः, पितृपुरुषाः, सज्जनाः, गुरुजनाः, अतिथयः च सन्ति। एतान् पूजयित्वा नरः यशस्वी भवति। तदनन्तरं सूक्तयः। कविः सूक्तयः। आत्मनः प्रतिकूलानि परेषां न समाचरेत्। यत् निजकृते अनुकूलं न भवति तत् अन्येषां कृते कदापि न करणीयम्। अंगारः शतधौतेन मलिनत्वं न मुञ्चति। अन्तर्मलिनचित्तानां सुखं स्वप्ने विदुर्लभम्। अंगारस्य यत् कृष्णरूपं शतवारं प्रक्षालनेन अपि न दूरीभवति। अस्य अर्थः भवति सः जातः दुर्गुणः कथमपि न दूरीभवति। उदारचरितानां तु वसुधैव कुटुम्बकम्। उदारहृदयाः जनाः समग्रं विश्वं स्वपरिवारवत् चिन्तयन्ति। पूर्णं श्लोकं वर्तते अयं निजः परो वेति गणना लघुचेतसाम्, उदारचरितानां तु वसुधैव कुटुम्बकम्। हंसो हि क्षीरमादत्ते तन्मिश्रा वर्जयत्यवः इति अभिज्ञानशाकुन्तलनाटकस्य षड् अङ्कस्य 28 श्लोकः वर्तते इदं। यथा हंसः क्षीरस्य नीरस्य च मिश्रणात् नीरं विहाय सारं क्षीरं गृह्णाति, तथैव विज्ञाः केवलं सारतत्त्वं गृह्णन्ति एव। दीर्घदर्शी सदा च स्यात्, चिरकारी भवेन्नहि। दूरदृष्ट्या कार्यं कुर्यात्, परन्तु दीर्घसूत्री न भवेत् कदापि। अस्तु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत् इति। पुनर्मिलामः
जयतु भारतम जयतु संस्कृतम। धन्यवाद।